अथ श्रीमद्वासुदेवानन्दसरस्वती कृत श्रीदत्तप्रबोधस्तवः अजितामृतयोगनिद्रिताच्युतशक्तिः स्वकृतातिमोहित द्युमुखे श्रुतिबन्दिगीततो भगवज्जागृहि जागृहित्र्यधीट् नित्यो हि यस्य महिमान हिमानमेति सत्वं महेश भगवन्मघवन्मुखेड्य उत्तिष्ठ तिष्ठदमृतैरमृतैरिवोक्तैर्गीतागमैश्च पुरुधापुरुधामशालिन् भक्तेषु जागृहि मुदा हि मुदारभावम् तल्पं विहाय सविशेष विशेष हेतुः यः शेष एष सकलः सकल स्वगीतैस्त्वं जागृहि श्रितपते तपते नमस्ते दृष्ट्वा जनान् विविधकष्टवशान् दयालुस्त्र्यात्मा बभूव सकलार्तिहरोऽत्र दत्तः अत्रेर्मुनैः सुतपसोऽत्र फलं च दातुं बुद्ध्यस्वसत्त्वमिह यन्महिमानियत्तः आयात्यशेष विनुतोऽप्यवगाहनाय दत्तोऽधुनेति सुरसिन्धुरपेक्षते त्वाम् क्षेत्रे तथैव कुरु संज्ञक ऐत्यसिद्धास्तस्थुस्तवाच मनदेश इनो दयात् प्राक् सन्ध्यामुपासितुमजोऽप्यधुनागमिष्यत्याकाङ्क्षते कृतिजनः प्रतिवीक्षते त्वाम् कृष्णातटेऽपि नरसिंहसुवाटिकायां सारार्तिकः कृतिजनः प्रतिवीक्षते त्वाम् गन्धर्वसंज्ञकपुरेऽपि सुभाविकास्ते ध्यानार्थमन्त्र भगवान् समुपैष्यतीति मत्वा स्थुराचरितसन्नियताप्लवाद्या उत्तिष्ठदेव भगवन्नत एव शीघ्रम् पुत्री दिवः खगगणान् सुचिरं प्रसुप्तान् उत्पातयत्यरुणगा अधिरुह्यतूषाः काषाय वस्त्रमपि धानमपावृणोद्यन् तार्क्ष्याग्रजोऽयमवलोकयतं पुरस्तात् शाटीनि भाभ्रपटलानि सुरेन्द्रकाष्ठा भागं यतीन्द्ररुरुधुर्गरुडाग्रजोतः अस्माभिरीश विदितो ह्युदितोऽयमेव चन्द्रोऽपि ते मुखरुचिं चिरगां जहाति द्वारेऽर्जुनस्तव च तिष्ठति कार्तवीर्यः प्रह्लाद एष यदुरेश मदालसाजः त्वां द्रष्टुकाम इतरे मुनयोऽपि चाह मुत्तिष्ठ दर्शय निजं सुमुखं प्रसीद एवं प्रबुद्ध इव संस्तवनादभूत्स मालां कमण्डलुमथोडमरुं त्रिशूलं चक्रं च शङ्खमुपरिस्थकरैर्दधानो नित्यं स मामवतु भावितवासुदेवः